न्यूयॉर्क टाइम्स इत्येतस्य समाचारपत्रस्य भारते कोविड 19 मृत्यु संबद्धे लेखे भारत प्रशासनेन स्वविरोधः प्रकटितः। स्वास्थ्य मंत्रालयेन प्रत्युत्तरे उक्तं यत् विश्व स्वास्थ्य संघटनस्य कोविड 19 मृत्यु प्रतिशततायाः कार्यप्रणाली नास्ति न्यायोचिताः। राजधान्यां दिल्ल्यां समीपवर्ती क्षेत्रेषु च नूतन कोरोना प्रकरणेषु वृद्धिः दृश्यते। यः 160+ नूतन प्रकरणानि समक्षम् आगतानि। स्थितिम् अभिलक्ष्य दिल्ली हरियाणा उत्तर प्रदेश राज्यैः सञ्चेतनाः प्रसारिताः। मॉरिशस देशस्य प्रधानमन्त्रिणः प्रविन्द कुमार जगन्नाथस्य 8-दिवसीया भारतयात्रा। असौ उभयोः देशयोः सम्बन्धान् दृढीकर्तुं प्रयासं करिष्यति। दिल्ल्यां गांधीनगरे वाराणस्यां च नैकेषु कार्यक्रमेषु सहभागं करिष्यति। दिल्ल्यां जहांगीरपुरी स्थाने ह्यः द्वयोः समुदाययोः मध्ये कलहः अभवत्। एतस्मिन् सन्दर्भे केन्द्रीय गृहमन्त्री अमितशाहः दिल्ल्याः आरक्षि आयुक्तेन विधिव्यवस्थायाः विशिष्ट आयुक्तेन च साकं चर्चां कृत्वा राजधान्यां विधि नियमानां पालनस्य निर्देशं दत्तवान्। भारतीय कनिष्ठ डेविस कप दलेन रचितः इतिहासः। कनिष्ठ दलेन निर्णायक चक्रे जापान दलं पराजितम्। एतत् प्रथमवारमस्ति यदा भारतेन एषा स्पर्धा विजिता। लिवरपूल इत्येतेन दलेन एफए कप इत्येतस्याः स्पर्धा मालिकायाः निर्णायक चक्रे प्राप्तं स्थानम्। उपान्त्यचक्रे मैनचेस्टर सिटी इत्येतत् दलं 3-2 इत्यनयोः अन्तरालेन पराजितम्। सादियो माने इत्येषः लिवरपूल दलाय 2 लक्षौ कृतवान्। अभिवादये अहमस्मि हेमलता, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण। केन्द्रीय स्वास्थ्य मंत्रालयेन अप्रैल मासस्य 16 दिनांकस्य प्रकाशिते एकस्मिन् न्यूयॉर्क टाइम्स इत्यस्य लेखे यस्य शीर्षको आसीत् भारतं वैश्विक स्तरे कोरोनातः मृतानां वृत्तं सार्वजनिकं कर्तुं विश्व स्वास्थ्य संघटनस्य प्रयासान् बाधते इत्यस्य सन्दर्भे प्रत्युत्तरं ख्यापितम्। भारतेन उक्तं यत् देशेन नैकेषु अवसरेषु विश्व स्वास्थ्य संघटन द्वारा प्रयोज्यमानां कार्यप्रणालीम् आदाय वैश्विक स्वास्थ्य निकायेन सह स्वीय चिन्ताः ख्यापिताः। मन्त्रालयः उक्तवान् यत् भारतम् अस्मिन् विषये विश्व स्वास्थ्य संघटनेन सह नियमित गहन प्रणाल्याः आदान प्रदानं कृतवत् आसीत्। मन्त्रालयेन उक्तं यत् भारतस्य मूलापत्तिः परिणामस्य विषये कदापि नासीत्, परम् एतस्य कृते स्वीकृत कार्यप्रणाली विषये अस्ति। प्रधानमंत्री नरेन्द्र मोदी सोमवासरात् 3-दिवसीय यात्रायै गुजरातं गमिष्यति। प्रधानमंत्री सोमवासरे गांधीनगरे विद्यालयानां कमांड एंड कंट्रोल सेंटर इत्येतस्य केन्द्रस्य निरीक्षणं करिष्यति। एतत् केन्द्रं प्रतिवर्षं 500 कोटितोप्यधिक डेटा सेट इत्येतस्य दत्तांश समूहस्य एकत्रीकरणं करोति। एषः प्रविधि विद्यार्थिनां प्रवीणतां वर्धितुं कृत्रिम बुद्धिमत्वस्य दत्तांश विश्लेषणस्य च माध्यमेन तेषां क्षमता निर्माणे योगदानं करोति। मंगलवासरे प्रधानमंत्री बनासकांठा क्षेत्रस्य दियोरदर क्षेत्रे विकास परियोजनाः राष्ट्राय समर्पयिष्यति, अन्यासां शिलान्यासं च करिष्यति। प्रधानमंत्री जामनगरे WHO ग्लोबल सेंटर फॉर ट्रेडिशनल मेडिसिन इत्येतस्य वैश्विक स्तरस्य पारंपरिक औषधि केन्द्रस्य आधारशिलां स्थापयिष्यति। बुधवासरे प्रधानमंत्री गांधीनगरे वैश्विक आयुष निवेश नवाचार सम्मेलनस्य उद्घाटनं करिष्यति। एतस्मिन् सम्मेलने निवेश क्षमतायाः वर्धने सहायं भविष्यति। एतदतिरिच्य एतेन नवाचार अनुसंधान विकास सहायोद्योगाः च वर्धिष्यन्ते। मॉरिशस देशस्य प्रधानमन्त्रिणः प्रविन्द कुमार जगन्नाथस्य 8-दिवसीयायै भारतयात्रायै आगमिष्यति। असौ उभयोः देशयोः सम्बन्धान् दृढीकर्तुं प्रयासं करिष्यति। असौ दिल्ल्यां गांधीनगरे वाराणस्यां च नैकेषु कार्यक्रमेषु सहभागं करिष्यति।
ध्यानास्पदं तथ्यमिदं यत् एषा यात्रा अप्रैल मासस्य 17 दिनांकतः 24 दिनांकं यावत् भविष्यति। एतस्मिन् सन्दर्भे विदेश मन्त्रालयेन विज्ञापितं यत् भारत मॉरिशस देशयोः मध्ये घनिष्ठाः सम्बन्धाः सन्ति। केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुर अद्य मुंबई नगरे 44वीं हुनर हाट इत्येतस्याः विपणेः उद्घाटनं करिष्यति। एतस्मिन् अवसरे तेन सह केन्द्रीयाल्पसंख्यक प्रकरणानां मंत्री मुख्तार अब्बास नकवीः अपि उपस्थितः भविष्यति। हुनर हाट इत्येषां विपणिः स्वदेशी उत्पादनानां संरक्षणाय तेषां वर्धनार्थम् एकः विश्वसनीयः लोकप्रियः मञ्चः अस्ति। ध्यानास्पदं तथ्यमिदं यत् मुंबई नगरे बांद्रा कोयला कॉम्प्लेक्स इत्येतस्य MMRDA प्रांगणे अप्रैल मासस्य 16 दिनांकतः 27 दिनांकं यावत् एतस्याः विपणेः आयोजनं क्रियते। दिल्ल्यां जहांगीरपुरी स्थाने ह्यः द्वयोः समुदाययोः मध्ये कलहः अभवत्। एतस्मिन् सन्दर्भे केन्द्रीय गृहमंत्री अमित शाहः दिल्ल्याः आरक्षी आयुक्तेन विधि व्यवस्थायाः विशिष्ट आयुक्तेन च साकं चर्चां कृत्वा राजधान्यां विधि नियमानां पालनस्य निर्देशं दत्तवान्। द्वन्द्वानन्तरं अधुना राजधान्यां उत्तरी बहि जनपदयोः अपि च घटनास्थले आरक्षिबलं नियुक्तम्। अस्याम हिंस्र घटनायाम ये व्रणिताः जाताः ते जहांगीरपुरी स्थिते चिकित्सालये प्रेषिताः। आरक्षिबलं च जनेभ्यः शान्ति व्यवस्थां पालयितुं निवेदितवान्। दिल्ल्याः आरक्षिबलस्य आयुक्तेन राकेश अस्थानाः ट्वीट माध्यमेन कथितवान् यत् उत्तर पश्चिमी जनपदे जाता घटना संप्रति नियंत्रणे अस्ति। अतिरिक्त आरक्षीदलं च पर्याप्त संख्यायां जहांगीरपुरी क्षेत्रे अपि अन्य संवेदनशील क्षेत्रेषु नियुक्तं कृतमस्ति। उच्च अधिकारिभ्यः निर्देशानि प्रदत्तानि सन्ति यत् ते क्षेत्रे पूर्ण ध्यानं दद्युः। जनाः च प्रार्थिताः यत् ते असत्य वार्तासु न विश्वसेयुः। राजधान्यां दिल्ल्यां समीपवर्ति क्षेत्रेषु च नूतन कोरोना प्रकरणेषु वृद्धिः दृश्यते। ह्यः 160 नूतन प्रकरणानि समक्षम् आगतानि। स्थितिमभिलक्ष्य दिल्ली हरियाणा उत्तरप्रदेश राज्यैः सञ्चेतनाः प्रसारिताः। कोविड महामारीं विरुध्य सर्वाधिक प्रभावी अस्त्र रूपेण समारब्धस्य सूच्यौषध अभियानस्य अन्तर्गतं देशे अधुना यावत् 10.94 अशीत्युत्तर 100 कोटितः अधिकानि कोविड रोधी सूच्यौषधानि सन्ति जनेभ्यः वितरितानि। ह्यः सायं 7 वादनपर्यन्तं 11 लक्षतः अधिकानि कोविड रोधी सूच्यौषधानि वितरितानि आसन्। तत्रैव 12 वर्षतः 14 वर्षपर्यन्तं आयुवर्गस्य किशोरेभ्यः अधुना पर्यन्तं 10.42 कोटितः अधिकानि कोविड रोधी सूच्यौषधानि सन्ति वितरितानि। स्वास्थ्य सेवायाः अग्रिमपंक्तेः कार्यकर्तृभिः सहितेभ्यः कतिपय विशेष वर्गीय लाभार्थिभ्यः अपि 10.52 कोटितः अधिकानि कोविड रोधी सूच्यौषधानि सन्ति वितरितानि। भारतीय जनता पार्टी इत्येतस्य दलस्य वरिष्ठ नेत्रा केन्द्रीय मन्त्रिणा च अनुराग ठाकुरेण कांग्रेस दलस्य अध्यक्षायाः सोनिया गांधी वर्यायाः सम्बद्ध स्ववक्तव्यस्य विषये स्पष्टीकृतं यत् कांग्रेस दलं निरन्तर पराजयस्य कारणात् एतादृशानि वचनानि कथयति। सममेव तेनोक्तं यत् देशस्य नागरिकाः निर्वाचनेषु कांग्रेस दलाय मतानि न यच्छन्ति। आयुष्मान भारत योजनायाः चतुर्वर्ष पूर्त्यवसरे केन्द्रीय स्वास्थ्य मंत्री मनसुख मंडाव्याः संपूर्णे देशे 1 लक्ष केन्द्रेषु ई संजीवनी दूरपरामर्श सुविधायाः शुभारंभं कृतवान्। ये केऽपि
बहुदूरं ग्रामेषु निवसन्ति तेपि अनया व्यवस्थया जनपद चिकित्सालयेषु अखिल भारतीय चिकित्सा संस्थाने चापि चिकित्सकीय परामर्शं स्वीकर्तुं शक्नुवन्ति। देशस्य एक लक्षतोऽपि अधिकानि स्वास्थ्य केन्द्राणि ई संजीवनी दूर परामर्श सौविध्य साकं निबद्धानि सन्ति। अस्मिन् अवसरे स्वास्थ्य मंत्री सप्त स्वास्थ्य एवं सुस्थिति केन्द्रस्य लाभार्थिभिः साकं आभासीय माध्यमेन संपर्कं साधितवान्। भारतीय कनिष्ठ डेविस कप दलेन रचितः इतिहासः। कनिष्ठ दलेन निर्णायक चक्रे जापान दलं पराजितम्। एतत् प्रथमवारम् अस्ति यदा भारतेन एषा स्पर्धा विजिता। लिवरपूल इत्येतेन दलेन एफए कप इत्येतस्याः स्पर्धा मालिकायाः निर्णायक चक्रे प्राप्तं स्थानम्। उपान्त्य चक्रे मैनचेस्टर सिटी इत्येतत् दलं 3-2 इत्यनयोः अंतरालेन पराजितम्। सादियो माने इत्येषः लिवरपूल दलाय 2 लक्षौ कृतवान्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्। We'll be right back.